श्री हनुमान रक्षा स्तोत्रम् वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छासुवर्णवर्णम् भजे ज्वलन्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्द शास्यकरमर्दनम् उद्दधीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिम् उखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छासुवर्णवर्णम् भजे ज्वलन्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्द शास्यकरमर्दनम् उद्दधीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिम् उखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छासुवर्णवर्णम् भजे ज्वलन्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे
भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र सास्यकरमर्दनम् उद्दरीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं उखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलन्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र सास्यकरमर्दनम्, उद्दरीक्षणकोदण्डं हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिम् उखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलन्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र सास्यकरमर्दनम् उद्दरीक्षणकोदण्डं
हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिम् उखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलन्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्रिषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्रद शास्यकरमर्दनम् उद्दधीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिम् उखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छा                                                                                                                   भजे ज्वलन्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्रिषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्रद शास्यकरमर्दनम् उद्दधीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिम् उखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं
भजे ज्वलन्त्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्रिषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्रद् सास्यकरमर्दनम् उद्दधीक्षणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं उखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलन्त्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्रिषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्रद् सास्यकरमर्दनम् उद्दधीक्षणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं उखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलन्त्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्रिषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं
भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्रद सास्यकरमर्दनम् उद्दधीक्षणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिम् उखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्रिषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीराम हृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदे दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्रद सास्यकरमर्दनम् उद्दधीक्षणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिम् उखाम्भोजं हरिं भजे।